क्षत्रं क्षत्रपते क्षत्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा इन्द्रो बलं बलपते बलमस्मिन् यज्ञे यजमानाय ददातु बृहस्पतिर्ब्रह्म ब्रह्मपदे ब्रह्मास्मिन् यज्ञे यजमानाय ददातु स्वाहा सविता राष्ट्रगो राष्ट्रपदे राष्ट्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा पूषा विषां वेट्पदे विषमस्मिन् यज्ञे यजमानाय ददातु स्वाहा सरस्वते पुष्टे पुष्टे पत्रे पुष्टे भस्मिन् यज्ञे यजमानाय ददातु स्वाहा त्वष्टापशूनां मिथुनानारोपकृद्रोपपदे रूपेणास्मिन् यज्ञे यजमानाय पशून् ददातु स्वाहा देवसुवामेतानि हवे गौः भवन्ति एतावन्तो वै देवानां सवा समान् प्रयच्छन्ति तेन गोसुवन्दे अग्निरेवैनं गृहपतेनागं सुवते स्वभवनस्पतेनां रुद्रः पशूनां बृहस्पतिर्वाचा इन्द्रो ज्येष्ठानां मित्रः सत्यानां वरुणो धर्मपतेनां एतदेव सर्वं भवति सवितात्वा प्रसवानागोदवतामिति हस्तग्रह्णादि प्रसूत्यै हे देवा देव सुवस्थेत्याः यथा यजुरे वै तत् महते क्षत्राय महत आधिपत्याय महते धनराज्यायेत्याः आशिषमे वैतामाशास्ते येषवो भरत राजा समस्माकं ब्राह्मणानागं राधेत्याः तस्मात् स्वराजानो ब्राह्मणा
नित्यन्नाम राज्यमधायित्याः राज्यमेवास्मिन् प्रतिदधाति विभिने द्वापयस्वति देवानां धेनुगं सुजुघा मनपस्फुरन्ति इन्द्रस्वमं पिबतु क्षेमो अस्तु नः श्रीवैकुण्ठविभक्ताय स्वामी पुष्करिणे तटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। So
చూచి చంచలమైన ఆత్మలందుండని అలవాటు చేసిని Thank you.
జీవన గిరిధర పాహి మాం పాహి మాం చక్రతీర్థ
భక్తి